ओम श्री ओपत्म नम श्रीमद्भगवीता अथ ध्यानम् ओम पार्थाय प्रतिबोधितां भगवता नारायणे व्याथिता पुराण पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी महा भगवती अषाद्यायीनी अम्बत्वामनुसंदधामी भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदोगा सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोण टा जथ जला गाधारनी लोपला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोर मकरा दुर्योधनावर्तिनी सोते खलु पांडवैरण नदी कंवर्तक केशव पाराशर्यच सरोजमल गीतागंधोत्कटमख्यास हरिकता संबोधनाबोधित लोके सज्जनषट्पदैरहरः पे पीयमानं मुदा भूयाद्भारतपङ्कजं कलिमला प्रध्वंसि नः श्रेयसे मूकं करोति वाचालम् पङ्गुम् लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदै ध्यानावस्थिततद्गतेन मनसा पश्यन्तीयम् योगिनः यस्यान्तम् न सुरासुरगणाः देवाय तस्मै नमः हरि ओम्